अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनष्टच्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता। नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीशाम्ब सदाशिवप्रसादसिद्ध्यर्थे शवे विनियोगः। ॐ अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। वर्षपूर्णमासात्मने तर्जनेभ्याम् नमः। चातुर्मासात्मने मध्यमाभ्याम् नमः। निरूढवसुबन्धात्मने शञ्च मे मयश्च मे प्रियम् च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सूश्च मे प्रसूश्च मे क्षीरम् च मे लयश्च मरुतम् च मे मृतम् च मे यक्ष्मम् च मे रामयश्च मे जीवातुश्च मे दीर्घायुत्वम् च मे रमित्रम् च मे भयम् च मे सुगम् च मे शयनम् च मे शूषा च मे सुदिनम् च मे। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते श्रीरुद्रम्। अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनष्टच्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता। नमः शिवायेति बीजम् शिवधरायेति शक्तिः महादेवायेति कीलकम् श्रीशाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः। अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। दर्शपूर्णमासात्मने तर्जनीभ्याम् नमः। चातुर्मास्यात्मने मध्यमाभ्याम् नमः। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यवपुतो दगिषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यातयुषः शिवतमा शिवम् बभूवते धनुः। शिवा शरव्या यातपतया नो रुद्रमृडया। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिजाकशीः। यामिषम् गिरिशन्तहस्ते विभक्ष्यस्तवे। शिवाङ्गिरित्रताम् कुरु माहि पुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाक्षा वदामसि। यथा नः सर्वमिद्यगतयक्ष्मगुम् सुमना असत्। अध्यवोचदधिभक्ता प्रथमो दैव्योऽभिषत्। अधीगश्च सर्वान् जम्भजन्तुम् उत अनेशन्नस्येषव आभुरस्य रिषङ्गधिः। याते हेतुर्मेषुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नातदाय धृष्णवे। उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने। वरिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो यैषुधिस्तबाले अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो।